अस्माकं भविष्यत् पुस्तकानां जीवनशैली तेषां धर्मः च। यदा मंगलग्रह पृथ्वी लोकस्य तृतीय कक्षा प्राप्स्यति तदा सः नूतना पृथिवी भविष्यति। सूर्यस्य अपि समीपस्थत्वात् वर्धितायाः ऊर्जायाः कारणात् तस्मिन् नूतने पृथिव्यां सर्वं जीवनम् एकं पदम् अधिकं विकसितं भविष्यति। ये जीवाः जीवन प्राक् आरभन्ते ते शीघ्रमेव शारीरिकरूपेण बलिष्ठाः सुन्दराः च भविष्यन्ति। ये जनाः पश्चात् जीवन आरभन्ते ते शारीरिक संरचनायाः दृष्ट्या किञ्चित् न्यूनाः भविष्यन्ति। परन्तु सत्यं स्वीकुर्वन् आज्ञापालने च कोऽपि व्यक्तिः स्वस्य शारीरिकरूपं न कृत्वा अधिक उन्नतः भवितुम् अर्हति। गोरा कृष्णा वा इत्यर्थः। तेषां सर्वेषां कृते दोहखण् एकमात्रं श्रेष्ठं च गुरुं भविष्यति। अनेकानि कष्टानि गत्वा अनेकानि मृत्युः पुनर्जन्मः च ते उच्च प्रौद्योगिक्याः युगं प्राप्नुयुः। तेषां यात्रा यत् प्लूटोनियन ग्रहमार्गात् आरब्धन् स्वमातृग्रहस्य पृष्ठभागे आरुह्य तया सह पदे पदे अग्रे गच्छन् तस्याः मातुः प्रत्येकं पदे विकासं कृत्वा तृतीय कक्षा प्राप्य मातृग्रहेण रक्षिता आसीत्। परन्तु पृथिव्यां प्राप्य ते ईश्वरस्य अन्वेषणम् आरभन्ते। ते स्वगृहे प्राप्तानि प्रमाणानि पश्यन्ति। जीवने ईश्वरेण च सम्बद्धानि उत्तराणि अन्वेष्टुं शास्त्राणाम् अध्ययनं करिष्यन्ति। ते पशुमनुष्यस्य कंकालस्य जीवाश्मस्य च अध्ययनं कृत्वा विकासस्य विषये मूलभूतसूचनाः ज्ञास्यन्ति। अपि च मानवसन्तैः लिखितानां धार्मिकग्रन्थानाम् आधारेण सृष्टीश्वरविषये भिन्न प्रत्ययैः सह अनेके धर्माः स्थापिताः भविष्यन्ति। केचन धर्माः विकासस्य वैज्ञानिक सिद्धान्तस्य विरोधं करिष्यन्ति। अस्मिन् काले तेषां सर्वेषां कृते अन्नम् आत्मरक्षणं च प्राधान्यं भविष्यति। पशवः मनुष्यान् हन्ति, मनुष्याः पशून् मनुष्यान् अपि हन्ति। परेषां रक्षणार्थं घोरसङ्घर्षे ते अन्ते श्रमं प्राप्नुयुः। ततः ते जीवनस्य अर्थं चिन्तयितुम् आरभन्ते। ईश्वरं च अन्वेष्टुम् आरभन्ते यः तान् सृष्टवान्। तेषां सर्वेषां कृते मृत्युः सर्वाधिकम् आह्वानात्मकं सङ्कटं भविष्यति। यदा तेषां प्रियजनस्य मृत्युः सम्मुखीभवति तदा तेषां मनसि बहवः चिन्तनप्रदाः प्रश्नाः आगमिष्यन्ति। येषु ईश्वरसम्बद्धाः प्रश्नाः अपि सन्ति। अन्नस्य आत्मरक्षायाः च कृते वधस्य प्रक्रियायां ते स्वस्य मूलभूतानाम् आवश्यकतानां कृते स्वस्य भविष्यत् पुस्तकानाम् आवश्यकतानां च कृते अधिकाधिकं सङ्ग्रहणं कर्तुम् आरभन्ते। अन्ते एषा अनन्तकामना लोभरूपेण परिणमिष्यति। स्पष्टं भवति। 2. स्पष्टतया यदा केचन जनाः अधिकं सञ्चयिष्यन्ति अन्ये च अभावेन जीवितुं प्रवृत्ताः भविष्यन्ति तदा एव ते नियमविनियमानां विकासम् आरभन्ते। तत्र राजानः शासकाः च सामान्यजनाः चतुराः भविष्यन्ति। सामान्यजनाः राज्ञः वचनं श्रुत्वा तस्य नेतारस्य आज्ञाम् अनुसृष्यन्ति। ते परस्परं हृत्वा सङ्गृह्य राज्यस्य नियमं पालनं कुर्वन्ति स्म। नियमभङ्गस्य तीव्रदण्डस्य भयं विना। सर्वेषां राष्ट्राणां स्वकीयाः नियमाः भविष्यन्ति। परन्तु ते परस्परम् अन्यैः देशैः सह च युद्धं करिष्यन्ति। अनन्तरं निरन्तरं च युद्धं भविष्यति। युद्धं कुर्वन्तः ते विश्वस्य निर्माणं कृतवती महाशक्तिः चिन्तयिष्यन्ति। कुत्र अस्ति इति च चिन्तयिष्यन्ति। युद्धं तेषां जीवनस्य स्वाभाविकः भागः भविष्यति। यदा ते चिन्तनम् आरभन्ते तदा आरभ्य युद्धम् आरभन्ते। ते शताब्दशः युद्धं करिष्यन्ति। युद्धेषु म्रियन्ते पुनर्जन्मश्च बहुवारं। तस्मिन् लोके भ्रातृभगिनीनां पतिपत्न्यानां ग्रामाणां राजजनानां राजादीनां च युद्धं सदा भविष्यति। ते सम्यक् इति सिद्धयितुं परस्परं युद्धं कुर्वन्तः भविष्यन्ति। ते अहङ्कारपूर्णाः भविष्यन्ति। तीव्रसङ्घर्षं गत्वा ते ईश्वरं प्रार्थयितुं शिक्षिष्यन्ति। ये च तान् सृष्टवान् सः एव तान् उद्धारयितुं शक्नोति इति बोधं प्राप्नुयुः। भाषायाः विकासेन सह तेषु बहवः मानवतायां विश्वासं कर्तुम् आरभन्ते।
सन्ताः उपदिशितु आरभन्ते यत् स्वस्य आवश्यकताभ्यः अधिकं वा न संग्रहणीयम्। ते तान् मृत्यु ईश्वरं च मनसि कृत्वा समुचित व्यवहारं नैतिकता सिद्धान्तान् अनुसरणं च शिक्षयिष्यन्ति। ते तान् कथं सुजीवनं जीवितु च शिक्षयिष्यन्ति तथा च स्वपत्न्याः, बालकानां, मातापितॄणां, समाजस्य, देशं प्रति स्वस्य अनिवार्य कर्तव्यं कथं कर्तव्यम्। बहवः सत्कर्मस्य प्रभावे विश्वासं कर्तुं शिक्षयिष्यन्ति, तथा च ईश्वरः सत्कर्मेण प्रसन्नः इति अवगमिष्यन्ति। ते अवगमिष्यन्ति यत् अस्मिन् जीवने सर्वविद्दुःखानां समाप्तयः एकमात्र उपायः ईश्वरस्य प्रीतिः एव भविष्यति। तस्य अन्तःकरणस्य स्वराः तस्य प्रेरणादायिनी एव भविष्यन्ति। केचन ईश्वर भक्ताः जनाः एतावन्तः उत्तमाः भविष्यन्ति यत् तेषां जीवनम् अन्येषां सत्कर्मणां कृते प्रेरयिष्यति। तत्र जनाः भविष्यन्ति ये एतावत् दुर्व्यवहारं करिष्यन्ति यत् ते सर्वान् भयभीताः करिष्यन्ति। तथापि ते सर्वे ईश्वरं स्वधर्म वा विश्वसिष्यन्ति। यथा यथा कालः गच्छति तथा तथा ते स्वगृहे रहस्यपूर्णानि स्थानानि प्राप्नुयुः। यथा अस्माभिः अस्माकं गृहे माचुपिच्चु इत्यादीनि स्थानानि प्राप्तानि। एतेषां कदा केन च निर्मिताः इति ज्ञातुं तेषां कृते असम्भवं स्यात्। अवतारकाले जीवितानां स्वपितॄणां विषये अधिकं ज्ञातुं इतिहासम् अन्वेष्टुं प्रयतन्ते। केचन विचित्रजनाः ईश्वरसहितं सर्वं जानन्ति इति दावान् करिष्यन्ति। सः अनुयायिभिः सह मिलित्वा स्वस्य जीवनदर्शनं निर्मास्यति। कालान्तरे सन्ताः नेतारः च शास्त्रस्य प्राचीनतमानि मौलिकशिक्षान् निर्वाहयन्तः धर्मस्य अवधारणा परिवर्तयन्ति स्म। यदा ते पठितुं लेखनं च शिक्षन्ति तदा ते केवलं ईश्वरस्य विषये कथाः प्रार्थनाः च लिखिष्यन्ति। ईश्वरप्रदत्तं लेखनदानं कृत्वा ईश्वरस्य स्तुति करिष्यन्ति। तेषां ईश्वरस्य महती आदरः भविष्यति। ईश्वरभयशीलाः च भविष्यन्ति। अतीव दीर्घकालं यावत् ते ईश्वरस्य क्रोधस्य भयात् मुखं न प्रक्षाल्य ईश्वरस्य नाम अपि न वदन्ति स्म। यदा ते केषुचित् विषयेषु असमताः भवन्ति तथा च समाधानं कर्तुं न शक्नुवन्ति तदा ते निर्णयं परमेश्वरस्य हस्ते त्यक्ष्यन्ति। यतोहि ते ईश्वरं बहु प्रेम करिष्यन्ति तथा च तस्य निर्णये पूर्णविश्वासः च भविष्यति। ते पत्रेषु शिलासु च लेखनं शिक्षिष्यन्ति। ईश्वरं कीदृशं कल्पयन्ति इति चित्राणि च आकर्षयिष्यन्ति। अधिकांशाः लेखकाः सन्तः स्यात्। सन्ताः एतत् तथ्यं न स्वीकुर्वन्ति यत् ते ईश्वरस्य विषये न जानन्ति, किन्तु तेषां मनसि यत् किमपि आगच्छति तत् लिखित्वा एव तिष्ठन्ति। नेतारः तान् लेखकान् प्रोत्साहयिष्यन्ति, सुविधां च प्रदास्यन्ति येन ते लेखनं कुर्वन्ति। तथा च केचन जनाः तेभ्यः आरामदायक जीवन आर्थिकलाभं च प्रदास्यन्ति। केचन सन्ताः ईश्वरस्य विषये हास्यकथाः लिखिष्यन्ति। तस्मिन् काले ते मन्यन्ते यत् तेषां पृथिवी प्लेट इव समतलं ब्रह्माण्डस्य केन्द्रे स्थिता अस्ति। अन्ये सर्वे ताराः सूर्यचन्द्रसहिताः तेषां परितः परिभ्रमन्ति। तेषां पृथिवी तु निश्चलतया स्थिता इति। यदा पृथिव्याः किं सवारः इति प्रश्नः उत्पद्यते तदा ते अज्ञानं न स्वीकुर्वन्ति, अपितु बहवः कथाः कल्पयिष्यन्ति। ते कृष्णस्य, येशुस्य, अवतारस्य च विषये पुस्तकानि प्राप्नुयुः, परन्तु तेषाम् अन्यग्रहेषु जीवनविषये ज्ञानस्य अभावः भविष्यति। यतोहि एतत् सत्यं केवलं सच्चिदानन्देन एव प्रकाशयितुं शक्यते। कदा केन शास्त्राणि लिखितानि, केन कथं च तस्मिन् गृहे आनीता इति तेषां कल्पना न स्यात्। यथा यथा कालः गच्छति तथा तथा ते गृहनिर्माणं, पशुपालनं च आरभन्ते। ते मानवतायाः कृते सामान्यनियमान् स्थापयितुं व्यापारान्, ग्रामान्, समाजान्, सम्बन्धान् च स्थापयितुं आरभन्ते। पतिपत्न्याः आदर्शसम्बन्धः तेषां कृते प्रमुखः विषयः भविष्यति। पश्चात् ते विद्युतादि सर्व इलेक्ट्रोनिक उपकरणानां यथा रेलदूरभाषाद्याविष्कारं कुर्वन्ति स्म, यथा वयं कृतवन्तः। जीवनस्य रहस्यानां समाधानं, जीवनस्य समस्यानां समाधानं च अन्वेष्टुम्।
आशा कृत्वा शास्त्रेषु अपि ध्यानं दास्यन्ति। तद्तिरिक्तं ते ईश्वरम् अन्वेष्टुं प्रयतन्ते एव। ग्रन्थानां पठनं, अनुवादः, तेभ्यः सत्यरहस्यानाम् उद्घाटनं च तेषां कृते अतिजटिलं कठिनं च स्यात्। यद्यपि तेषां अवगमन क्षमता उन्नता अभवत्, कदाचित् समाधानम् अन्वेष्टुं स्थाने ते अधिक प्रश्नेषु अधिक समस्यासु च उलझन्ति। बहुनां भ्रान्तग्रन्थानां श्रान्ताः केचन साधवः भविष्यन्ति। ते साधवः जनान् स्वगृहात् निरर्थक ग्रन्थानि बहिः क्षिपन्तु। तस्य स्थाने मानवता तेषां स्थापिता जीवनशैली च आलिङ्गेतुं प्रार्थयन्ति स्म, किन्तु दुर्भाग्येन ते कदापि ग्रन्थेभ्यः मुक्तिं न प्राप्नुयुः। एकं ग्रन्थं परित्यज्य अपि सद्यः क्रान्तिसाधस्य ग्रन्थे लप्यन्ते, तस्मिन् लप्यन्ते च। एकस्मात् कूपात् निर्गत्य सद्यः परं कूपं प्लविष्यन्ति इत्यर्थः। कदाचित् अन्धकारं विद्यायां, विशेषतः निराशासमये, अन्यत् के कर्तव्यमिति न ज्ञात्वा सान्त्वनार्थं ग्रन्थेभ्यः मार्गदर्शनं याचयिष्यन्ति। किन्तु अधिकांशं ग्रन्थाः दोषपूर्णं भविष्यति, तस्मात् ते सम्यक् मार्गस्य अशुभमार्गस्य च भेदं कर्तुं न शक्ष्यन्ति। राजानः शासकाः च शक्तिशालिनः भविष्यन्ति। जनसमूहः तान् नेतारः राजानः वा श्रोष्यति ये तेषां सञ्चितं धनं स्थापयितुं समर्थाः भविष्यन्ति। प्रतिफलरूपेण राजा तान् पश्यति स्म, आवश्यकतानुसारं न्यायं च करोति स्म। राजा कस्यापि शास्त्रस्य कस्यापि दर्शनस्य च नाशं कर्तुं वा कस्यापि दर्शनस्य शिखरं प्रति उन्नति कर्तुं वा समर्थः भविष्यति। यत्किमपि स्मारकं राजा ईश्वरस्य नाम्ना निर्मातुम् इच्छति तस्य निर्माणं करिष्यति। सम्पूर्णा जनसंख्या राज्ञां वा नेतारं वा कृते अत्कं कार्यं करिष्यति। यः कश्चित् तस्य विरोधं करोति सः एतावत् तीव्रदण्डं प्राप्स्यति यत् कोऽपि तस्य इच्छाविरुद्धं गन्तुं चिन्तयतु न साहसं करिष्यति। तस्मिन् काले तस्याः पृथिव्याः अपि अस्माकं पृथिवीमातुः सदृशाः महाद्वीपाः स्युः, यथा अमेरिका, एशिया इत्यादयः। अस्माकं ग्रहे अवतारः सह घोर इतिहासं निर्मातुं ये उत्तरदायी आसन् तेषां कृते अस्य नूतनावतारस्य अनुयायिनः अतीव द्वेषन्ते। अस्माकं वर्तमानकाले ये धर्माः सन्ति ते सर्वे तस्मिन् काले पुनः उद्भवन्ति, परन्तु नूतनमोक्षदातृणाम् अनुयायिभ्यः निर्मितः नूतनः धर्मः तस्मिन् ग्रहे सर्वाधिकं सम्मानितः भविष्यति। तेषां जीवनशैली, राजाभ्यः स्थापिताः प्रार्थनाविधयः च भिन्नाः भवन्ति स्म। यथा मोमोत्पादक भूमिभ्यः जनाः प्रार्थनायां मोमस्य उपयोगं कुर्वन्ति स्म, नारिकेलोत्पादक भूमिभ्यः नारिकेलस्य उपयोगं कुर्वन्ति स्म। ते स्वप्रार्थनार्थं भिन्नानां भाषाणाम् उपयोगं करिष्यन्ति। तेषां वस्त्रधारणस्य मार्गः अपि भिन्नः भविष्यति। उष्णस्थानेषु निवसन्तः जनाः शिथिलवस्त्राणि धारयिष्यन्ति, शीतस्थानेषु निवसन्तः जनाः कोटादिगुरुवस्त्राणि धारयिष्यन्ति। यदा ते समीपस्थदेशान् पश्यन्ति तदा ते अवगमिष्यन्ति यत् तेषां वासः, प्रार्थना च तेभ्यः सर्वथा भिन्ना अस्ति। ते भेदस्य कारणं न अवगमिष्यन्ति। अन्यदेशेभ्यः जनाः नास्तिकाः सन्ति वा ईश्वरं न विश्वसन्ति इति कल्पयिष्यन्ति। ते स्वजीवनशैली प्रेम्णा समीपस्थेषु देशेषु प्रचलितं जीवनशैली द्वेष्टि च भविष्यन्ति। ते तावत् द्वेष्टि करिष्यन्ति यत् अन्यशास्त्राणि स्वगृहे आनेतुं न साहसं करिष्यन्ति। तेषां पूजास्थलानां गमनस्य दूरतः दर्शनस्य वा विचारः एव तेषां वितृष्णायाः भयेन च कम्पयति स्म। ते स्वदेवं प्रेम करिष्यन्ति, परन्तु परेषां प्रति द्वेषः सर्वत्र प्रसृतः भविष्यति। ईश्वरस्य नाम्ना ते यात्रिक पोतान् समुद्रे मज्जयिष्यन्ति। यात्रिकाः आकाशात् विमानं निक्षिपन्ति स्म। यात्री रेल्यानानि, बसयानानि च विस्फोटयन्ति स्म। स्वगृहेषु जनान् जीवितान् दहन्ति स्म, अथवा जीवितान् कूपेषु क्षिपन्ति स्म। अन्यधर्माणां प्रार्थनागृहाणां स्थाने स्वकीयाः प्रार्थनागृहाणि स्थापयिष्यन्ति। अन्यधर्मस्य पुण्यपुस्तकानि दह्य खड्गधन्बलेन अनुयायिना धर्मं परिवर्तयिष्यन्ति। ते अन्येषां स्वदर्शनेषु जीवनपद्धतिषु च परिवर्तयितुं किमपि करिष्यन्ति। ते सुन्दराणि गीतानि, काव्यानि च लिखित्वा स्वस्य ईश्वरस्य प्रति महत् प्रेम्णा अभिव्यक्ति कुर्वन्ति स्म।
कथाना पुस्तकाना च लेखन् वयं च तस्य स्तुति गायित्वा एतादृशं सुन्दरं सङ्गीतं निर्मास्यामः यत् श्रोतारः विस्मिताः त्यक्ष्यन्ति। तेषां नेत्रयोः अश्रुपातः भविष्यति यदा ते स्वस्य अद्भुतस्य ईश्वरस्य, तस्य दयालुतायाः, तस्य क्षमाशीलस्य स्वभावस्य, तस्य सद्भावस्य च विषये वदन्ति। तेषां ईश्वरस्य प्रति प्रेम एतावत् महत् भविष्यति यत् तेषां शिरः भ्रमति। तस्य महिमा प्राचीनमृत भाषायां गायन्तः अपि ते न अवगच्छन्ति। यदि अन्यधर्मस्य जनाः स्वधर्मस्य विषये विवादं कुर्वन्ति अथवा ईश्वर प्रेमस्य आलोचना कुर्वन्ति तर्हि ते तान् अक्षतं न त्यक्ष्यन्ति। धर्म असहिष्णुता तेषां नित्यं युद्धकलहयोः कारणं भविष्यति। अन्ते तेषां सङ्गीतं, तेषां धार्मिकज्ञानं, तेषां गृहाणि, तेषां काराः, तेषां उपलब्धयः च एतावत् परिष्कारं प्राप्तवन्तः भविष्यन्ति यत् ते अभिमानी भूत्वा अस्मिन् जगति एतादृशं ज्ञानं केवलं ते एव सन्ति इति विश्वासं करिष्यन्ति। विडम्बना अस्ति यत् अस्मात् समयात् शताब्दपूर्वं यदा तेषां किमपि नासीत् तदापि तेषां प्रत्ययाः समानाः आसन्। परन्तु इदानीं तेषां अन्येषां मूर्खीकरणस्य मार्गः अधिकं वैज्ञानिकः चतुरः च भविष्यति। अनेके यशलुब्धाः धनबुद्धियुक्ताः च सन्ताः ईश्वरस्य त्राता, देवः वा दूतः वा इति दावान् करिष्यन्ति। अधिक धनयुक्ताः राजनेतारः भ्रष्टाः भविष्यन्ति। जनसमूहं मूर्खं कृत्वा मतग्रहणे निपुणाः भविष्यन्ति। बहवः जनाः कोटिकोटिजनानाम् आहारं दातुं शक्नुवन्ति अन्नं सङ्गृह्य सुरक्षितस्थानेषु सङ्ग्रहीष्यन्ति। ते यममृत्युदेवम् आह्वानं करिष्यन्ति। निर्धनाः धनिना कृते जय जयकारं करिष्यन्ति। येषां लोभेन कोटिकोटिबुभुक्षितानां जनानां मृत्युः भविष्यति। धनिना चोराः मीडियाद्वारा प्रसिद्धाः भविष्यन्ति। अधर्मः सर्वत्र प्रसृतः भविष्यति। सन्ताः अधिकं धनिनः बुद्धिमन्तः च भविष्यन्ति। धार्मिक प्रचारकैः भ्रमिताः ते यावत् प्रलयस्य महती घटनायाः दिवसं यावत् ईश्वरं न ज्ञास्यन्ति। ते स्वस्य ईश्वरस्य नामधेन बृहत् चर्चमन्दिरादीनि निर्मास्यन्ति। ते ज्ञास्यन्ति यत् वयं तेषां पूर्वजाः सच्चिदानन्द अवतारण हस्तकपाटं शृङ्खलाबद्धं कारागारं च कृतवन्तः। स्वप्रार्थनागृहेषु ते अस्य हृदयविदारकस्य आयोजनस्य दृश्यं निर्मास्यन्ति। ते स्वप्रार्थनागृहे एकस्मिन् लघुकारागारकोष्ठे निरुद्धायाः निर्दोषायाः तनावग्रस्तस्य आघातग्रस्तस्य दुःखितायाः भयभीतायाः च महिलायाः प्रतिमा निर्मास्यन्ति। बहवः जनाः कारागारस्य कोष्ठस्य पुरतः मोमबत्तयः प्रज्वालयिष्यन्ति, प्रार्थयिष्यन्ति च अस्माकं देव, अस्माकं दयालु माता, कृपया अस्मान्, अस्माकं प्राणान् अस्मात् कारागारात् शरीरान् बहिः निष्कासयतु। बहवः प्रचारकाः कारागारस्थस्य महिलायाः विषये भिन्नाः व्याख्याः भविष्यन्ति। ईश्वरः कारागारं न गतः इति च वदिष्यन्ति। एषः ईश्वरस्य मार्गः अस्ति यत् वयम् आत्मा अस्य शरीरस्य अन्तः अथवा अस्य कारागाररूपस्य जगतः अन्तः निरुद्धाः स्मः तथा च केवलं दयालुः ईश्वरः एव अस्मान् अस्मात् माया इत्यादि पञ्जरात् मुक्तुं शक्नोति। अस्य अवतारस्य नामधेन चर्चसहस्राणि भविष्यन्ति। अनेकेषु चर्चमन्दिरेषु पवित्रमहिलायाः हीरकयुक्ताः प्रतिमाः गृहीताः भविष्यन्ति तथा च जनाः अन्येषां प्रभावितं कर्तुं हीरकयुक्ताः सुवर्णलम्बकाः भवन्ति स्म यत् ते सज्जनानाम् उद्धाराय पृथिव्याम् आगतः त्रातारं विश्वसन्ति इति। अनेक मन्दिरेषु कारागारस्थायाः पवित्रस्य प्रतिमायुक्ताः ध्वजाः उत्थापिताः भविष्यन्ति। द्वेष्यन्ति परधर्मजनान् ये पवित्रा अपमानं कृत्वा कारागारं कृतवन्तः। ते स्वधर्मस्य विषये बहु सद्विषयाणि लिखन्ति स्म। ये रूढिवादिना धर्माणां विषये बहु दुष्टानि च लिखन्ति स्म। ये पवित्रमहिलां दिव्यमात्रं ज्ञातुं असफलाः आसन्। अस्यावतारस्य नाम्ना बहवः विनाशकाः घोराः च युद्धानि भविष्यन्ति। ते ज्ञास्यन्ति यत् कारागारे स्थित्वा अवतारः शारीरिकं मानसिकं च आघातं प्राप्नोत् यस्य तुलना पृथिव्याम् अन्यैः वेदनाभिः सह कर्तुं न शक्यते।
ते ज्ञास्यन्ति यत् अस्माकम् अवतारः अपमानितः अभवत् तथा च जनाः तस्य विषये बहवः मलिनाः दुष्टाः च वचनाः वदन्ति स्म यथा एकः नकली ईश्वरः, नकली मसीहा, वञ्चकः, ठगः इत्यादयः। ते आविष्करिष्यन्ति यत् अस्माकं जगति बहवः वञ्चकाः, मिथ्यादेवाः, मिथ्यागुरुवाः, धनग्राहकाः नेतारः च आसन् ये शीघ्रं धनं प्राप्तुम् इच्छन्ति स्म। ते मिथ्यादेवाः अज्ञानः अनुयायिभ्यः कोटिप्यः च कृताः। मूर्खाः अनृतम् आलिङ्गयन्ति स्म, अनृतं च समर्थयन्ति स्म। ते अस्माभिः निर्मितम् इतिहासं द्वेष्टि किन्तु तस्मात् शिक्षिष्यन्ति। तानि एव त्रुटयः न पुनः कर्तुं प्रयतन्ते। अन्यान् अमानवीयान् वदिष्यन्ति तथा च अस्माकं मूर्खकर्माणि द्वेष्टि। परन्तु अन्ते यदा तेषां अवतारः वा त्राता वा तेषु प्रकृतितः भवति तदा ते तानि एव त्रुटयः करिष्यन्ति ये अस्माभिः कृताः अथवा अस्माकं पूर्वं कृताः। मूर्खाभिमानी स्तुतिक्षुधा हठलोलुब्धा च भविष्यन्ति। यथा यथा अधिकं दुःखं सहन्ते तथा तथा तेषां परमेश्वरस्य प्रति प्रेम्णा विकासः भवति। ईश्वरस्य विषये कथ्यन्ते सति तेषां नेत्रेषु अश्रुपातः भविष्यति। ते अदृश्यम् ईश्वरं गभीरं प्रेम करिष्यन्ति। ईश्वरस्य नाम्ना किमपि कर्तुं ते सर्वदा सज्जाः भविष्यन्ति। ते ईश्वरस्य साहाय्यार्थं क्रन्दिष्यन्ति। विचित्रतम वस्तु अस्ति यत् ते ईश्वरं न जानन्ति इति न स्वीकुर्वन्ति। ते ईश्वरं बहुधा विचित्ररूपेण भिन्नरूपेण च कल्पयिष्यन्ति। तेषां दशकशः भिन्नाः ग्रन्थानि प्रार्थनाविधयः च भविष्यन्ति। तेषां हृदयेषु ते ज्ञास्यन्ति यत् तेषां ग्रन्थेषु विचित्रमार्गेषु च किमपि वास्तविकं नास्ति, परन्तु तेषां अहङ्कारः एतावत् प्रबलः भविष्यति यत् ते तत् स्वीकुर्वितुं न अपितु मृताः भवितुम् इच्छन्ति। यः कञ्चित् तेभ्यः यथार्थं वक्तुं प्रयत्ते तस्य वधं करिष्यन्ति। ते अन्धाः धनस्य कृते सर्वथा उन्मत्ताः भविष्यन्ति। अनियमः च सर्वेषां जीवने शासनं करिष्यति। ये वयं परीक्षायां सफलाः भूत्वा स्वर्गं प्राप्नुमः ते नूतनपृथिव्याः तेषां जनानां समस्यानां कारणं समाधानं च ज्ञास्यन्ति। स्वर्गात् पूर्णवृद्धाः जनाः तान् दया अनुभविष्यन्ति, तान् वक्तुम् इच्छन्ति च। हे हठिनः निर्दोषाः जनाः युद्धं त्यजन्तु। तेषु निष्प्रयोजनेषु धर्मेषु किमपि अवशिष्टं नास्ति, अतः तान् त्यजतु। सत्पुरुषः भवतु। क्षुधार्तैः आवश्यकतावशात् च जनानां सह स्वदनं भोजनं च साझा कुर्वन्तु। भूलोकस्य तस्मिन् अस्थायी गृहे यूय जनाः चिरं न तिष्ठन्। धनचिन्तन्या आध्यात्मिक नेत्रेण अनुसरणं त्यजन्तु। स्वस्य मातृगृहेण सह प्रत्यक्षतया संवादं कुर्वन्तु तथा च स्वस्य गृहस्य केन्द्रे स्थितेन अतिगामा चन्द्रेश्वरेण सह संवादं कुर्वन्तु। अस्माकं पृथिवीमातुः तस्याः गर्भे जीवनप्रदायाः च चमत्काराः शिक्षन्तु, अवगन्तु च प्रयध्वम्। भवतः मूर्खप्रत्ययानाम् अनुसरणं कृत्वा किमपि न लभ्यते, परन्तु यदि भवन्तः सत्पुरुषः भूत्वा सत्यं स्वीकृत्य सत्कर्माणि कुर्वन्ति तर्हि भवतः सर्वं दुःखं समाप्तं भविष्यति। सत्ये विश्वासं कुरुत। पृथिवीमातुः विषये विश्वासं कुरुत। स्वस्य ईश्वरस्य विषये विश्वासं कुरुत। स्वस्य कर्मणे विश्वासं कुरुत। भवतः भविष्यं भवतः हस्ते अस्ति।